इमां लोकान् कामान्नि कामरूप्यनुसञ्चरन् एतत्सामगायम् नास्ते हा बृहा बृहा अहमन्नादो ओहमन्नादः अहग्स्वागहृदहग्स्वागहृदहग्स्वागहृद अहमस्मि प्रथमजातस्य पूर्वम् देवेभ्यो अमृतस्य न भाई यो मा ददाति स देवमा अहमन्नमन्नमदम् धमामि अहम् विश्वम् भुवनमध्यभवान् सुवर्णज्योतिः य एवम् वेद इत्युपनिषदे हिरण्यवर्णाम् हरिणीम् सुवर्णरजस्रजाम् चन्द्राम् हिरण्मणीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीम् స్వామిని ముందు క్షీరంతో అభిషేకిస్తారు, తరువాత చందనం సమర్పిస్తారు, పై తీర్థంతో అభిషేకిస్తారు. అశ్వపూర్వాम् వదభద్రాम् హస్తినాద ప్రబోధినీम् శ్రీరందేవీముపస్పదే శ్రీర్మాదేవీర్జుదదాम् కాంసోస్మితాम् హిరణ్యప్రాకారమార్తాम् జ్వలంతీम् ప్రకృతాम् తత్పయంతీम् పద్మే స్థితాम् పద్మవర్ణాन् స్వామిహోపస్పదే స్థిరम् చంద్రాम् ప్రభాసాम् యశసా జ్వలంతీम् స్థిరम् లోకే దేవదృష్టాముదారాम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मेणस्य ताम् ताम् गृहे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः सत्यफलाहितपदानुगन्वागान्तधराश्च वाक्या लक्ष्मीः उपैदुमान् देवतः कीर्तिश्च मणिनाथा महादेव्यै विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् धनुर्धरायै विद्महे सर्वविद्यै च धीमहि तन्नो धरा प्रचोदयात् इमां लोकान् कामान्नि कामरूप्यनुसञ्चरन् एतत्सामगायम् नास्ते हा बृहा बृहा अहमन्नादो ओहमन्नादो अहग्स्वागहृदहग्स्वागहृद अहमस्मि प्रथमजातस्य पूर्वम् देवेभ्यो अमृतस्य न भाई यो मा ददाति स देवमा अहमन्नमन्नमदम् धमामि अहम् विश्वम् भुवनमध्यभवान् सुवर्णज्योतिः य एवम् वेद इत्युपनिषदे हिरण्यवर्णाम् हरिणीम् सुवर्णरजस्रजाम् चन्द्राम् हिरण्मणीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीम् స్వామిని ముందు క్షీరంతో అభిషేకిస్తారు, తరువాత చందనం సమర్పిస్తారు, పై తీర్థంతో అభిషేకిస్తారు. అశ్వపూర్వాम् వదభద్రాम् హస్తినాద ప్రబోధినీम् శ్రీరందేవీముపస్పదే శ్రీర్మాదేవీర్జుదదాम्
कांसोऽस्मिताम् हिरण्यप्राकाराभार्ताम् ज्वलन्तीम् प्रकृताम् तत्परन्तीम् पद्मे स्थिताम् पद्मवर्णाम् स्वाभिहोपस्पदे स्थिरम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् स्थिरम् लोके देवदुष्टामुदाराम् ताम् पद्मिनीम् शरणमहम् प्रपद्ये लक्ष्मीर्मेणस्य ताम् ताम् दृढे आदित्यवर्णे तपसाधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः सत्यफलाहितपदानुगन्वागान्तधराश्च वाक्या लक्ष्मीः उपैदुमान् दैवतः कीर्तिश्च मणिनाथा